अक्षर पुरुषोत्तम सिद्धांत गानम। હવે બ્રહ્મ વિદ્યાની વ્યાખ્યા કરીએ છીએ। येनाक्षरं पुरुषं वेद, येनाक्षरं पुरुषं वेद, सत्यं प्रोवाच, सत्यं प्रोवाच, तां तत्त्वतो ब्रह्म विद्याम्, तां तत्त्वतो ब्रह्म विद्याम्, अथातो ब्रह्म जिज्ञासा, अथातो ब्रह्म जिज्ञासा। હવે અક્ષર બ્રહ્મનો મહિમા કહેવામાં આવે છે। ॐ ब्रह्मविदाप्नोति परम्, ॐ ब्रह्मविदाप्नोति परम्, सत्यं ज्ञानमनन्तं ब्रह्म, सत्यं ज्ञानमनन्तं ब्रह्म, अक्षरात् सम्भवतीह विश्वम्, अक्षरात् सम्भवतीह विश्वम्। एतस्य वा अक्षरस्य प्रशासने गार्गि, एतस्य वा अक्षरस्य प्रशासने गार्गि, सूर्याचन्द्रमसौ विधृतौ तिष्ठतः, सूर्याचन्द्रमसौ विधृतौ तिष्ठतः। एतस्य वा अक्षरस्य प्रशासने गार्गि, एतस्य वा अक्षरस्य प्रशासने गार्गि, द्या वा पृथिव्यौ विधृते तिष्ठतः, या वा पृथिव्यौ विधृते तिष्ठतः। एतदालम्बनं श्रेष्ठम्, एतदालम्बनं श्रेष्ठम्, एतदालम्बनं परम्, एतदालम्बनं परम्, एतदालम्बनं ज्ञात्वा, एतदालम्बनं ज्ञात्वा, ब्रह्मलोके महीयते, ब्रह्मलोके महीयते। दिव्ये ब्रह्मपुरे ह्येष व्योम्यात्मा, दिव्ये ब्रह्मपुरे ह्येष व्योम्यात्मा, प्रतिष्ठितः, प्रतिष्ठितः, मनोमयः प्राणशरीरनेता, मनोमयः प्राणशरीरनेता। यो वा एतदक्षरं गार्गि, यो वा एतदक्षरं गार्गि, अविदित्वास्माल्लोकात्रैति, अविदित्वास्माल्लोकात्रैति, सकृपणः, सकृपणः, अथ य एतदक्षरं गार्गि, अथ य एतदक्षरं गार्गि, विदित्वास्माल्लोकात्रैति, विदित्वास्माल्लोकात्रैति, स ब्राह्मणः, स ब्राह्मणः। હવે પુરુષોત્તમ પરબ્રહ્મના મહિમાનું ગાન કરવામાં આવે છે। अक्षरात् परतः परः, अक्षरात् परतः परः, पुरुषान्न परं किञ्चित्, पुरुषान्न परं किञ्चित्, सा काष्ठा सा परागतिः, सा काष्ठा सा परागतिः। उपासते पुरुषं ये ह्यकामास्ते, उपासते पुरुषं ये यकामास्ते, शुक्रमेतदतिवर्तन्ति धीराः, शुक्रमेतदतिवर्तन्ति धीराः। ब्रह्मभूतः प्रसन्नात्मा, ब्रह्मभूतः प्रसन्नात्मा, न शोचति न काङ्क्षति, न शोचति न काङ्क्षति, समः सर्वेषु भूतेषु, समः सर्वेषु भूतेषु, मद्भक्तिं लभते पराम्, मद्भक्तिं लभते पराम्। હવે બ્રહ્મ સ્વરૂપ ગુરુહરિના મહિમાનું ગાન કરવામાં આવે છે। तद्विज्ञानार्थं तद्विज्ञानार्थं सगुरुमेवाभिगच्छेत् समित्पाणिः, सगुरुमेवाभिगच्छेत् समित्पाणिः। श्रोत्रियं ब्रह्म निष्ठम्,
श्रोत्रियं ब्रह्म निष्ठं यः सेतुरीशानानाम् यस्तेतुरीजानानाम् अक्षरं ब्रह्म यत्परम् अक्षरं ब्रह्म यत्परम् अभयं तितीर्षतां पारम् अभयं तितीर्षतां पारम् नाचिकेतं शकेमहि नाचिकेतं शकेमहि यस्य देवे परा भक्तिर् यस्य देवे परा भक्तिर् यथा देवे तथा गुरौ यथा देवे तथा गुरौ तस्यैते कथिता ह्यर्थाः तस्यैते कथिता ह्यर्थाः प्रकाशन्ते महात्मनः प्रकाशन्ते महात्मनः ॐ